कार्तिक पौर्णिमेच्या निमित्ताने धनवृद्धी व्यापार वृद्धी रोगबाढा पीडा निवारण करणारे शिवस्तोत्र व लक्ष्मी स्तोत्रचे श्रवण पठन अवश्य करावे चला श्रवण करूया शिवस्तोत्र भवाय चंद्रचूडाय निरगुणाय गुणात्मने काल कालाय रुद्रा नीलग्रीवाय ममगलं वृषारूढाय भीमाय व्याघ्रच माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मद्धुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालभूषाय व्योमकेशाय केशाय सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यव्यतकारिणे त्र्यभ्यम्बकाय सुशान्ताय त्रिलोकेशाय मंगलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उक्राय त्रिपुरत्नाय वामदेवाय मङ्गलम् सद्यो जाताय शर्वाय दिनिविज्ञानप्रदायिनेशाणाय नमस्तुभ्यां पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं मम गलाष्टकमेतद्वै शमभोर्यः कीर्ति यद्दिने तस्य मृत्युभयं नास्ति रोगपीडाभयं तथा श्रीलक्ष्मीस्तोत्रम् न मात कमले पद्मायत सुलोचने श्रीविष्णुरुत्कमलस्ते विश्वमात नमोऽस्तु ते लक्ष्मी लक्ष्मीप्रसीदसतता विश्वमातर् नमोऽस्तु ते महेन्द्रसदने त्वं श्रीरुक्मिणी कृष्णभामिनी चन्द्रे प्रभा सूर्ये विश्वमातर् नमोऽस्तु ते स्मितानने जगद्धात्री शरणे सुखवर्धिनी जातवेत्सि दहने विश्वमातर्नमोऽस्तु ते ब्रह्ममाणि त्वं सर्जनासि विष्णु त्वं पोषिका सदा शिवो संहारिका शक्ति विश्वमातर्नमोऽस्तु ते त्वया शुरा गुणी विद्या कुलीनका कलाशीलकलापाढ्यै विश्वमातर्नमोऽस्तु ते त्वया गजसुरङ्गश्च स्तोणस्तृणं सरस्सदः देवो गृहङ्कणश्रेष्ठा विश्वमातर्नमोऽस्तु ते त्वया पक्षिः पशुशय्या रत्नं पृथ्वी श्रेष्ठशोद्धा महालक्ष्मी विश्वमातर्नमोऽस्तु ते लक्ष्मी श्रीकमले पद्मे रमेपद्मो भवेसति अब्धिजयविष्णुपत्नी त्वं प्रसीद सततं प्रिये